सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः उत्तरायणः ग्रीष्मऋतुः ज्येष्ठमलमासस्य कृष्णपक्षषष्ठीतिथिः सौरवासरश्च चुकाब्द अष्टविंशत्यधिक-एकपञ्चाशत्शतं विक्रमसंवत् त्रयशीत्यधिक-द्विसहस्रं जून् मासस्य षष्ठीतारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। ଅନୁଭବୀ ହୋଇ ଦେଖ ମୋତେ ତୋର ପାଶ, ତର୍କ ପାଷାଣ୍ଡ ଶାସ୍ତ୍ରରେ ନ ପଶିତୁ ରସ। କାମିନୀ କାଞ୍ଚନ କାମରେ ଯେହି ଜଡ଼ିଥାଏ ତାଙ୍କୁ ପାଇବ ନାହିଁ।